अस्य श्रीशालिग्रामस्तोत्रमन्त्रस्य श्रीभगवान् ऋषिः नारायणो देवता अनुष्टुभ्यन्तः श्रीशालिग्रामस्तोत्रमन्त्रजपे विनियोगः युधिष्ठिर उवाच श्रीदेवदेवदेवेश देव देवतार्चनमुत्तमम् तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तम श्रीभगवानुवाच चोत्तरे तीरे गिरिराजस्य दक्षिणे दशयोजनविस्तीर्णा महाक्षेत्रवसुन्धरा शालिग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयो संगमो यत्र मुक्तिस्तत्र न संशयः शालिग्रामशिला यत्र यत्र शिला, उभयो संगमो यत्र मुक्तिस्तत्र न संशयः आजन्मकृतपापानाम् प्रायश्चित्तम् प्यगिच्छति शालिग्रामशिलावारि पापहारि नमोऽस्तु ते अकालमृत्युहरणम् सर्वव्याधिविनाशनम् विष्णोः पादोदकम् पीत्वा शिरसा धारयाम्यहम् शङ्कमध्ये स्थितम् तोयम् भ्रामितम् लग्नम् मनुष्याणाम् ब्रह्महत्यादिकम् दहेत् स्नानोदकम्पिबे नित्यम् चक्राङ्कितशिलोद्भवम् प्रक्षाल्य इति दत्तोऽयम् ब्रह्महत्याम् व्यपोहति अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक्फलमवाप्नोति विष्णोर्नैवेद्य भक्षणात् युक्ताम् तुलसीम् च मिश्रिताम् विशेषतः पादजलेन विष्णोः योष्णाति नित्यम् पुरतो मुरारेः प्राप्नोति यज्ञायुतकोटिपुण्यम् खंडिताफुटिता अग्निद्धा यत्र तत्र दोषो न विद न मंत्र पूजनम नीर्थम न चावना न स्तीर्नोपचार्च शालिग्राशिलार्चने ब्रह्महत्यादिकम् पापम् मनोवाक्यसम्भवम् शीघ्रम् नश्यति तत्सर्वम् शालिग्रामशिलार्चनात् नानावर्णमयं चैव नानाभोगेन वेष्टितम् तथा वरप्रसादेन लक्ष्मीकान्तम् वदाम्यहम् यणोद्भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तम् वदाम्यहम् कृष्णे शिलातले यत्र सूक्ष्मम् चक्रम् च दृश्यते सौभाग्यम् सन्ततिम् धत्ते